अथ शनैश्चरकवचम्। ॐ अस्य श्रीशनैश्चरकवचमहामन्त्रस्य काश्यपऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, शं बीजं, नं शक्तिः, मं कीलकं। मम शनैश्चरग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। शां अङ्गुष्ठाभ्यां नमः, शीं तर्जनीभ्यां नमः, शूं मध्यमाभ्यां नमः, शां अनामिकाभ्यां नमः, शौं कनिष्ठिकाभ्यां नमः, शः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। शां हृदयाय नमः, शीं शिरसे स्वाहा, शूं शिखायै वषटे, शैं कवचाय हुं, शौं नेत्रत्रयाय वौषटे, शः अस्त्राय फटे, भूर्भुवः सुवरोमिति दिग्बन्धः।